बध्नीमो वयमञ्जलिं प्रतिदिनं बन्धच्छिदे देहिनां कन्दर्पागमतन्त्रमूलगुरवे कल्याणकेळीभुवे कामाक्ष्या घनसारपुञ्जरजसे कामद्रुहश्चक्षुषाम् मन्दारस्तबकप्रभामदमुषे मन्दस्मितज्योतिषे सद्रीचे नवमल्लिकासु मनसां नासाग्रमुक्तामणेः आचार्याय मृणालकाण्डमहसां नैसर्गिकाय त्विषे स्वर्धुन्यासः युध्वने हिमरुचेरर्थासनाध्यासिने कामाक्ष्याः स्मितमञ्जरी धवलिमाद्वैताय तस्मै नमः कर्पूरद्युतिचातुरीमतितरा मल्पीयसीं कुर्वती दौर्भाग्योदयमेव संविदधति दौशाकरीणां त्विषां क्षुल्लानेव मनोज्ञमल्लिनिकरान् पुल्लानपि व्यञ्जति कामाक्ष्या मृदुलस्मितां सुलहरी कामप्रसूरस्तु मे यातीनस्तनमण्डलोपरि लसत्कर्पूरलेपायते या नीलेक्षणरात्रिकान्तिततिषु ज्योत्स्ना प्ररोहायते या सौन्दर्यधुनीतरङ्गततिषु व्यालोलहंसायते कामाक्ष्या शिशिरीकरोतु हृदयं सा मे स्मितप्राचुरी येषां गच्छति पूर्वपक्षसरणिं कौमुद्वतश्वेतिमा येषां सन्ततमारुरुक्षति तुलाकक्ष्यां शरच्चन्द्रमाः येषामिच्छति कम्बुरप्यसुलभामन्ते वसत्प्रक्रियाम् कामाक्ष्या ममतां हरन्तु मम ते हासत्विषामङ्कुराः आशासीमसु सन्ततं विदधति नैसाकरीं व्याक्रियाम् कासानामभिमानभङ्गकलना कौसल्यमाबिभ्रति ईशानेन विलोकिता सकुतुकं कामाक्षि ते कल्मषक्लेशापायकरी चकास्ति लहरी मन्दस्मितज्योतिषाम् आरूढस्य समुन्नतस्तनतटी साम्राज्यसिंहासनम् कन्दर्पस्य विभोर्जगत्त्रयजयप्राकट्यमुद्रानिधेः यस्याश्चामरचातुरीं कलयते रश्मिच्छटा चञ्चला सा मन्दस्मितमञ्जरी भवतु नः कामाय कामाक्षि ते शम्भोर्या परिरम्भसम्भ्रमविधौ नैर्मल्यसीमानिधिः गैर्वाणीव तरङ्गिणी कृतमृदुस्यन्दां कलिन्दात्मजाम् कल्माषीकुरुते कळङ्कसुषमां कण्ठस्थलीचुम्बिनीम् कामाक्ष्यास्मितकन्दली भवतु सा कल्याणसन्दोहिनी जेतुं हारलतामिव स्तनतटीं सञ्जग्मुषी सन्ततम् गन्तुं निर्मलतामिव द्विगुणितां मग्ना कृपास्रोतसि वक्तुं विस्मयनीयतामिव हरं रागाकुलं कुर्वती मञ्जुस्ते स्मितमञ्जरी भवभयं मथ्नातु कामाक्षि मे श्वेतापि प्रकटं निशाकररुचां मालिन्यमातन्वती सीतापि स्मरपावकं पशुपतेः संदुःक्षयन्ती सदा स्वाभाव्यादधराश्रितापि नमतां मुच्चैर्दिशन्ती गतिम् कामाक्षि स्फुटमन्तरा स्फुरतु नस्त्वन्मन्दहासप्रभा
तप्तश्रीसरसीजले तरलित भ्रूवल्लिकल्लोलिते कालिं नादधती कटाक्षजनुषा माधुरतीं व्यापृतिं निर्निद्रामलपुण्डरीककुहना पाण्डित्यमाबिभ्रती कामाक्षा स्मितचातुरी मम मनः कातुर्यमुन्मूलयेत् नित्यं बाधितबन्धुजीवमधरं मैत्रीजुषं पल्लवैः शुद्धस्य द्विजमण्डलस्य च तिरस्कर्तारमप्याश्रिता या वै मल्यवती सदैव नमतां चेतः पुनीतेतरां कामाक्ष्या हृदयं प्रसादयतु मे सा मन्दहासप्रभा दृह्यन्ती तमसे मुहुः कुमुदिनी साहाय्यमाबिभ्रती यान्ती चन्द्रकिशोरशेखरवपुः सौधाङ्गणे प्रेमखणम् ज्ञानाम्भोनिधिवीचिकां सुमनसां कूलं कषां कुर्वती कामाक्षा स्मितकौमुदी हरतु मे संसारतापोदयम् काश्मीरद्रवधातु कर्दमरुचा कल्माषतां बिभ्रती हंसौघैरिव कुर्वती परिचितिं हारीकृतैर्मौक्तिकैः वक्षोजन्मतुषारशैलकटके सञ्चारमातन्वती कामाक्ष्या मृदुलस्मितद्युतिमयी भागीरथी भासते कम्बोर्वंशपरम्परा इव कृपासन्तानवल्ली भुवः सम्पुल्लस्तबका इव प्रसृमरा मूर्ताः प्रसादा इव वाक्पीयूषकणा इव त्रिपथगा पर्यायभेदा इव भ्राजन्ते तव मन्दहासकिरणाः काञ्चीपुरी नायिके वक्षोजे घनसारपत्ररचना भङ्गी सपत्नायिता कण्ठे बन्धुरदन्तपत्रकुहना व्यापारमुद्रायिता ओष्ठश्रीनिकुरुम्बपल्लवपुटे प्रेमखप्रसूनायिता कामाक्षि स्फुरतां मदीयहृदये त्वन्मन्दहासप्रभा येषां बिन्दुरिवोपरि प्रचलितो नासाग्रमुक्तामणिः येषां दीनैवाधिकण्ठमयते हारः करालम्बनम् येषां बन्धुरिवोष्ठयोररुणिमा दत्ते स्वयं रञ्जनम् कामाक्ष्याः प्रभवन्तु ते मम शिवोल्लासाय हासां पुराः या जाड्याम्बुनिधिं क्षिणोति भजतां वैरायते कैरवैः नित्यं या नियमेन याचयत ते कर्तुं त्रिनेत्रोत्सवम् बिम्बं चान्द्रमसं च वञ्चयति या गर्वेण सा तादृशी कामाक्षि स्मितमञ्जरी तव कथं ज्योत्स्नेत्यसौ कीर्त्यते
आरूढारभसात्पुरः पुररिपोः आश्लेषणोपक्रमे याते मातरुपैति दिव्यतटिनी शङ्काकरी तत्क्षणम् ओष्ठौ वेपयति ध्रुवौ कुटिलयत्यानम्रयत्याननम् तां वन्दे मृदुहासपूरसुषमा एकाम्रनाथप्रिये वक्रेन्दोस्तव चन्द्रिकास्मितरुचिः वल्गुस्फुरन्ती सताम् स्याच्छेद्युक्तमिदं चकोरमनसां कामाक्षि कौतूहलम् एतच्चित्रमहर्निशं यदधिकामेषां सदा गाहते बिम्बोष्टद्युमणिप्रभास्वपि च यद्दिग्भोगमालम्बते सादृश्यं कलसाम्बुधेर्वहति ते कामाक्षि मन्दस्मितं शोभामोष्ठरुचां च विद्रुमभवा एतद्भिदां ब्रूमहे एकस्मादुदितं पुरा किल पपौ सर्वः पुराणः पुमान् एतन्मध्यसमुद्भवां रसयते माधुर्यरूपं रसम् उत्तुङ्गस्तनकुम्भशैलकटके विस्तारि कस्तूरिका पत्रश्रीजुषि चञ्चलास्मितरुचः कामाक्षि ते कोमलाः सन्ध्यादीधितिरञ्जिता इव मुहुः सान्द्राधरज्योतिषा व्यालोलामलशारदाभ्रसकल व्यापारमातन्वते क्षीरं दूरत एव तिष्ठतु कथं वैमल्यमात्रादिदं मातस्ते सह पाठवीधिमयतां मन्दस्मितैर्मञ्जुलैः किं चेयं तु विदास्ति दोहनवसाद् एतत्तु संजायते कामाक्षि स्वयमर्थितं प्रणमताम् एत्यत्तु दोद्युह्यते कर्पूरैरमृतां सुभिर्जननिते कान्तैश्च चन्द्रातपैः मुक्ताहारगुणैः मृणालवलयैः मुग्धस्मितश्रीरियम् श्रीकाञ्चीपुरनायिके समतया संस्तूयते सज्जनैः तत्तादृङ्मम तापशान्ति विधये किं देवि मम दायते मध्ये गर्भितमञ्जुवाक्यलहरी माध्वीजरी शीतला मन्दारस्तबकायते जननि ते मन्दस्मितां सुच्छटा यस्या वर्धयितुं मुहुर्विकसनं कामाक्षि कामद्रुहो वल्गुर्वीक्षणविभ्रमव्यतिकरो वासं तमासायते बिम्बोष्टद्युतिपुञ्जरञ्जितरुचिः त्वन्मन्दहासच्छटा कल्याणं गिरिसार्वभौमतनये कल्लोलयत्वासु मे पुल्लन्मल्लिपिनद्दहल्लकमयी मालेवया पेसला श्रीकाञ्चीश्वरि मारमर्धितुः पुरो मध्ये मुहुर्लम्बते बिभ्राणा शरदभ्रविभ्रमदशां विद्योतमानाप्यसौ कामाक्षि स्मितमञ्जरी किरति ते कारुण्यधारारसम् आश्चर्यं शिशिरीकरोति
जगतीमालोक्य चैनामहो कामं खेलति नीलकण्ठहृदयं कौतूहलान्दोलितम् प्रेम्खत्प्रौढकटाक्षकुञ्जकुहरेषु अत्यच्छगुच्छायितम् वक्त्रेन्दुच्छविसिन्धुवीचिनिचये स्वेन प्रतानायितम् नैरन्तर्यविजृम्भितस्तनतटे नैचोलपट्टायितम् कल्माषं कबळीकरोतु मम ते कामाक्षि मन्दस्मितम् पीयूषं तव मन्दरस्मितमिति व्यर्थैव शापप्रथा कामाक्षि ध्रुवमीदृशं यदि भवे एतत् कथं वा शिवे मन्दारस्य कथालवं न सहते मत्तातिमन्दाकिनीम् इन्दुं निन्दति कीर्तितेऽपि कलसी पाथोऽतिमीर्ष्यायते विश्वेषां नयनोत्सवं वितनुतां विद्योततां चन्द्रमाः विख्यातो मदनान्तकेन मुकुटीमध्ये च सम्मान्यताम् आहा किं जातमनेन हाससुषमा आलोक्य कामाक्षि ते कालं किमवलम्बते खलु दशां कल्माषहीनोऽप्यसौ चेतः शीतलयन्तु नः पशुपते प्रानन्दजीवातवो नम्राणां नयनाध्वसीमसुसर चन्द्रातपोपक्रमाः संसाराख्यसरोरुहाकरखलीकारे तुषारोत्कराः कामाक्षि स्मरकीर्तिबीजनिकरास्त्वन्मन्दहासाङ्कुराः कर्मौघाख्यतमः कचाकचिकरान् कामाक्षि संचिन्तये त्वन्मन्दस्मितरोचिषां त्रिभुवन क्षेमं करानङ्कुरान् ये वक्त्रं शिशिरश्रियो विकसितं चन्द्रातपाम्भोरुह द्वेषोद्घोषणचातुरीमिव तिरस्कर्तुं परिष्कुर्वते कुर्युर्नः कुलशैलराजतनये कूलं कषं मङ्गलम् कुन्दस्पर्धनचुञ्चवस्तव शिवे मन्दस्मितप्रक्रमाः ये कामाक्षि समस्तसाक्षिनयनं सन्तोषयन्त्यान्तरम् कर्पूरप्रकरा इव प्रसृमराः पुंसामसाधारणाः कम्रेण स्नपयस्व कर्मकुहनाचोरेण मारागमव्याख्याशिक्षणदीक्षितेन विदुषामक्षीणलक्ष्मीपुषा कामाक्षि स्मितकन्दलेन कलुषस्फोटक्रियाचुञ्चुना कारुण्यामृतवीचिका विहरण प्राचुर्यधुर्येण माम् त्वन्मन्दस्मितकन्दलस्य नियतं कामाक्षि शङ्कामहे बिम्बः कश्चन नूतनः प्रचलितो नैशाकरः सीकरः किञ्च क्षीरपयोनिधिः प्रतिनिधि सर्वाहिनी वीचिका बिम्बो कोऽपि विडम्ब एव कुहना मल्लीमतल्लीरुचः दुष्कर्मार्कनिसर्गकर्कशमः सम्पर्कतप्तम् मिळत्पङ्कं शङ्करवल्लभे मम मनः काञ्चीपुरालङ्क्रिये अम्ब त्वन्मृदुलस्मितामृतरसे मङ्क्त्वा विधूय व्यथाम् आनन्दोदयसौधशृङ्गपदवीम् आरोढुमाकाङ्क्षति
नम्राणां नगराजशेखरसुते नाकालयानां पुरः कामाक्षि त्वरया विपत्प्रशमने कारुण्यदाराः किरन् आगच्छं तमनुग्रहं प्रकटयन् आनन्दबीजानि ते नासीरे मृदुहास एव तनुते नाथे सुधासीतलः कामाक्षि प्रथमानविभ्रमविधिः कन्दर्पदर्पप्रसूः मुग्धस्ते मृदुहास एव गिरिजे मुष्णातु मे किल्बिषम् यं द्रष्टुं विहिते करग्रहवुमे शम्भुस्त्रपामीलितम् स्वैरं कारयति स्म ताण्डवविनो दानण्डिना तण्डुना क्षुण्णं केनचिदेव धीरमनसा कुत्रापि नानाजनैः कर्मग्रन्थिनियन्त्रितैरसुगमं कामाक्षि सामान्यतः मुक्तेर्द्रष्टुमशक्यमेव मनसा मूढस्य मे मौक्तिकम् मार्गं दर्शयतु प्रदीप इव ते मन्दस्मितश्रीरियम् ज्योत्स्नाकान्तिभिरेव निर्मलतरं नैशाकरं मण्डलम् हंसैरेव शरद्विलाससमये व्याकोचमम्भोरुहम् स्वच्छैरेव विकस्वरैरुडुगणैः कामाक्षि बिम्बं दिवः पुण्यैरेव मृदुस्मृतैस्तव मुखं पुष्णाति शोभाभरम् मानग्रन्थिविदुं तुदेन रभसादास्वाद्यमाने नवप्रेमाडम्बरपूर्णिमाहिमकरे कामाक्षि ते तत्क्षणम् आलोक्य स्मितचन्द्रिकां मुहुरिमामुन्मीलनं जग्मुषीं चेतस्सीलयते चकोरचरितं चन्द्रार्थचूडामणेः कामाक्षि स्मितमञ्जरीं तव भजे यस्यास्त्विषामङ्कुरान् आपीनस्तनपानलालसतया निःशङ्कमं केशयः ऊर्ध्वं वीक्ष्य विकर्षति प्रसृमरानुद्दामया सुण्डया सूनुस्ते बिसशङ्कया सुकुहना दन्तावळग्रामणीः गाढाश्लेषविमर्दसम्भ्रमवशाद् उद्धाममुक्ता गुणप्रालम्बे कुचकुम्भयोर्विगलिते दक्षद्विषो वक्षसि या सख्येन पिनह्यति प्रचुरया भासा तदीयां दशाम् सा मे खेलतु कामकोटिहृदये सान्द्रस्मितां सुच्छटा मन्दारे तव मन्धरस्मितरुचां मात्सर्यमालोक्यते कामाक्षि स्मरशासने च नियतं रागोदयो लक्ष्यते चान्द्रीषु द्युतिमञ्जरीषु च महादोषाङ्कुरो दृश्यते शुद्धानां कथनीदृशी गिरिसुते शुद्धा दशा कथ्यताम् पीयूषं खलु पीयते सुरजनैः दुग्धाम्बुधिर्मथ्यते माहेशैश्च जटाकलापनिगळैः मन्दाकिनी नह्यते सीतांशुः परिभूयते च तमसा तस्मादनेतादृशी कामाक्षि स्मितमञ्जरी तव वचो वैदग्ध्यमुल्लङ्घते आशङ्के तव मन्दहासलहरीम् अन्यादृशीं चन्द्रिका एकाम्रे सकुटुम्बिनी
प्रतिपदं यस्याक्तभासङ्गमे वक्षोजाम्बुरुहेन ते रचयतः काञ्चिद्दशां कौमलीम् हास्याम्भोरुहमम्ब किञ्च शनकैरालम्बते पुल्लताम् आस्तीर्णादरकान्तिपल्लवचये पातं मुहुर्जग्मुषी मारद्रोहिणि कन्दलत्स्मरज्वालावलिर्व्यञ्जति निन्दन्ति घनसारहारवलय ज्योत्स्नामृणालानि ते कामाक्षि स्मितचातुरी विरहिणी रीतिं जगाहेतराम् सूर्यालोकविधौ विकासमधिकं यान्ति हरन्ति तमः सन्दोहं नमतां निजस्मरणतो दोषाकरद्वेषिणी निर्यान्ति वदनारविन्दकुहरान् निर्धूतजाड्या नृणां श्रीकामाक्षि तव स्मितद्युतिमयी चित्रीयते चन्द्रिका कुण्ठीकुर्युरमीकुबोधघटनाम् अस्मन्मनोमाधिनीम् श्रीकामाक्षि शिवङ्करास्तव शिवे श्रीमन्दहासां पुराः ये तन्वन्ति निरन्तरं तरुणिमस्तम्बेरमग्रामणीः कुम्भद्वन्द्वविडम्बिनी स्तनतटे मुक्ताकुताडम्बरम् प्रेङ्खं तसरदम्बुदा इव शनैः प्रेमानिलैः प्रेरिताः मज्जन्तो मदनारिकण्ठसुषमासिन्धौ मुहुर्मन्धरम् श्रीकामाक्षि तव स्मितां सुनिकराः श्यामायमानश्रियो नीलाम्बोधरनैपुणीं ततैतो निर्निद्रयन्त्यञ्जसा व्यापारं चतुराननैकविहृतौ व्याकुर्वती कुर्वती रुद्राक्षग्रहणं करेण सततं वागूर्मिकल्लोलिता उत्फुल्लं धवलारविन्दमधरीकृत्य स्फुरन्ती सदा श्रीकामाक्षि सरस्वती विजयते त्वन्मन्दहासप्रभा कर्पूरद्युतितस्करेण महसा कल्माषयत्याननम् श्रीकाञ्चीपुरनायिके पतिरिव श्रीमन्दहासोऽपि ते आलिङ्गत्यति पीवरां स्तनतटीं बिम्बाधरं चुम्बति प्रौढं रागभरं व्यनक्ति मनसो धैर्यं धुनीतेतरां वैसद्येन च विश्वतापहरण क्रीडापटीयस्तया पाण्डित्येन पचेलिमेन जगतां नेत्रोत्सवोत्पादने कामाक्षि स्मितकन्दलैस्तव तुला मारोढुमुद्योगिनी ज्योत्स्नासौ जलराशिपोषणतया दूष्यां प्रपन्नादशाम् लावण्याम्बुजिनी मृणालवलयैः शृङ्गारगन्धद्विपग्रामण्यः श्रुतिचामरैस्तरुणिम स्वाराज्यबीजाङ्कुरैः आनन्दामृतसिन्धुवीचिपृषतैः आस्याब्जहंसैस्तव श्रीकामाक्षि मथानमन्दहसितैः मत्कं मनः कल्मषम् उत्तुङ्गस्तनमण्डली परिचलन् माणिक्यहारच्छटा चञ्चच्छोणिमपुञ्जमध्यसरणिं मातः परिष्कुर्वती या वैदग्ध्यमुपैति शङ्करजटा
कान्तारवाटी पतत् सर्वापि पयसः स्मितद्युतिरसौ कामाक्षि ते मञ्जुला सन्नामैकजुषा जनेन सुलभं संसूचयन्ती शनैः उत्तुङ्गस्य चिरादनुग्रहतरोरुत्पत्स्यमानं फलम् प्राथम्येन विकस्वरा कुसुमवत् प्रागल्भ्यमभ्येयुषी कामाक्षि स्मितचातुरी तव मम क्षेमङ्करी कल्पताम् धानुष्काग्रसरस्य लोलकुटिल भ्रूलेखया बिभ्रतो लीलालोकशिलीमुखं नववयः साम्राज्य लक्ष्मीपुषः जेतुं मन्मथमर्दिनं जननि ते मन्दस्मितप्रक्रमो वल्गुर्विभ्रमभूभृतो वितनुते सेनापतिप्रक्रिया यन्नाकम्पतकालकूटकबळीकारे चुचुम्बेन यद् ग्लान्या चक्षुषि रूक्षितानलसिखे रुद्रस्य तत्तादृशं चेतो यत्प्रसभं स्वरजरसिखि ज्वालेन लेलिह्यते तत्कामाक्षि तव स्मितां सुकणिका हेलाभवं प्राभवम् सम्भिन्नेव सुपर्वलोकतटिनी वीचीचयैर्यामुनैः सम्मिश्रेव शशाङ्कदीप्तिलहरी नीलैर्महानीरदैः कामाक्षि स्फुरिता तव स्मितरुचिः कालाञ्जनस्फर्थिना काळिम्ना कचरोचिषां व्यतिकरे काञ्चिद्दशामश्नुते जानीमो जगदीश्वरप्रणयिनि त्वन्मन्दहासप्रभां श्रीकामाक्षि कुमुद्वतीमभिनवां येषा यतः सर्वदा आस्येन्दोरवलोकने पशुपतेरभ्येति सम्फुल्लतां तन्द्रालुस्तदभावयेव तनुते तद्वैपरीत्यक्रमम् यां तीलोहितभानमभ्रतटिनी धातुच्छटाकर्धमैः भान्ती बालगभस्तिमालिकिरणैः मेघावली शारदी बिम्बोष्टद्युतिपुञ्जचुम्बनकला सोणायमानेन ते कामाक्षि स्मितरोचिषा समदसा मारोढुमाकाङ्क्षते श्रीकामाक्षि मुखेन्दुभूषणमिदं मन्दस्मितं तावकं नेत्रानन्दकरं तथा हिमकरो गच्छेद्यथा तिग्मतां सीतं देवि तथा यथा हिमजलं संतापमुद्रास्पदम् श्वेतं किञ्च यथा तथा मलिनतां धत्ते च मुक्तामणिः त्वन्मन्दस्मितमञ्जरीं प्रसृमरां कामाक्षि चन्द्रातपं सन्तः सन्ततमामनन्त्यमलता तल्लक्षणं लक्ष्यते अस्माकं न धुनोति तापमधिकं धूनोति नाभ्यन्तरं ध्वान्तं तत्खलु दुःखिनो वयममी केनेति नो विद्महे नम्रस्य प्रणयप्ररोहकलह छेदाय पादाब्जयो मन्दं चन्द्रकिशोरशेखरमणेः कामाक्षिरागेण ते बन्धूकप्रसवश्रियं जितवतो बंहीयसीं तादृशीं बिम्बोष्टस्य रुचिं निरस्य हसित ज्योत्स्नावयस्यायते मुक्तानां परिमोचनं विदधत तत्प्रीतिनिष्पादिनी भूयो दूरत एव धूतमरुतः
तत्पालनं तन्वती उद्भूतस्य जलान्तरादविरतं तद्धूरतां जग्मुषी कामाक्षि स्मितमञ्जरी तव कथं कम्बोस्तुलामश्नुते श्रीकामाक्षि तव स्मितद्युतिझरी वैदग्ध्यलीलायितम् पश्यन्तोऽपि निरन्तरं सुविमलं मन्या जगन्मण्डले लोकं हासयितुं किमर्थमनिशं प्राकाश्यमातन्वते मन्दाक्षं विरहय्य वस्तु विभवं मन्दारचन्द्रादयः क्षीराब्देरपि शैलराजतनये त्वन्मन्दमासस्य च श्रीकामाक्षिवलक्षमोदयनिधेः किञ्चिद्विदां ब्रूमहे एकस्मै पुरुषाय देवि सददौ लक्ष्मीं कदाचित् पुरा सर्वेभ्योऽपि ददात्यसौ तु सततं लक्ष्मीं च वागीश्वरी श्रीकाञ्चीपुररत्नदीपकलिके तान्येव विश्वान्तरे चाकोराणि चराचरेश्वरि परं धन्यानि मन्यामहे कम्पातीरकुटुम्बचङ्क्रमकला चुञ्चूनि चञ्चूपुटैः नित्यं यानि तव स्मितेन्दुमहसाम् आस्वादमातन्वते शैत्यप्रक्रममाश्रितोऽपि नमतां जाड्यप्रधां धूनयम् नैर्मल्यं परमं गतोऽपि गिरिशं वैमल्यमुल्लासयन् लीलालापपुरःसरोऽपि सततं वाचं यमान् प्रीणयन् कामाक्षि स्मितरोचिषां तव समुल्लासः कथं वर्ण्यते श्रोणीचञ्चलमेखलामुखरितं लीलागतं मन्थरं भ्रूवल्लीचलनं कटाक्षवलनं मन्दाक्षवीक्षाचरणं यद्वैदग्ध्यमुखेन मन्मथरिपुं सम्मोहयत्यञ्जसा श्रीकामाक्षि तव स्मिताय सततं तस्मै नमः कुर्महे श्रीकामाक्षि मनोज्ञमन्दहसितज्योतिः प्ररोहे तव स्फीतस्वेतिमसार्वभौमसरणि प्रागल्भ्यमभ्येयुषी चन्द्रोऽयं युवराजतां कलयते चेटीधुरं चन्द्रिका गङ्गा सा च सुधाझरी सहचरी साधर्म्यमालम्बते ज्योत्स्ना किं तनुते फलं तनुमता मौष्ण्यप्रशान्तिं विना त्वन्मन्दस्मितरोचिषा तनुमतां कामाक्षि रोचिष्णुना सन्तापोऽपि निवार्यते नववचः प्राचुर्यमङ्कुर्यते सौन्दर्यं परिपूर्यते जगति सा कीर्तिश्च सञ्चार्यते वैमल्यं कुमुदस्त्रियां हिमरुचः कान्त्यैव संदुक्ष्यते ज्योत्स्नारोचिरपि प्रदोषसमयं प्राप्यैव सम्पद्यते स्वच्छत्वं नवमौक्तिकस्य परमं संस्कारतो दृश्यते कामाक्ष्यास्मितदीधितेर्विसदिमा नैसर्गिको भासते प्राकास्यं परमेश्वरप्रणयिनि त्वन्मन्दहासश्रियः श्रीकामाक्षि मम क्षिणोतु ममता वैचक्षणीमक्षयां यद्भीत्येव निलीयते हिमकरो मेघोधरे सुप्तिकागर्भे मौक्तिकमण्डली च सरसी मध्ये मृणाली च सा हेरम्बे च गुहे च हर्षभरितं वात्सल्यमङ्कुरयत् मारद्रोहिणि पूरुषे सह भुवं
प्रेमाङ्कुरं व्यञ्जयत् आनम्रेषु जनेषु पूर्णकरुणा वैदग्ध्यमुत्तालयत् कामाक्षि स्मितमञ्जरी तव कथं कारं मया कथ्यते सङ्क्रुद्धद्विजराजकोऽप्यविरतं कुर्वन् द्विजैः सङ्गमम् वाणी पद्धति दूरगोऽपि सततं तत्साहचर्यं वहन् अश्रान्तं पशुदुर्लभोऽपि कलयन् पत्यौ पशूनां रतिम् श्रीकामाक्षि तव स्मितामृतरसस्यन्दो मयि स्यन्दताम् श्रीकामाक्षि महेश्वरे निरुपम प्रेमाङ्कुरप्रक्रमम् नित्यं यः प्रकटीकरोति सहजा मुन्निद्रयन्माधुरीं तत्तादृक्तव मन्दहासमहिमा मातः कथं मानितां तन्मूर्ध्नासुरनिम्नगां च कलिका निन्दोश्च तां निन्दति ये माधुर्यविहारमण्डपभुवो ये शैत्यमुद्राकरा ये वै सद्यदशा विशेषसुभगा स्ते मन्दहासाङ्कुराः कामाक्ष्या सहजं गुणत्रयमिदं पर्यायतः कुर्वतां वाणी गुम्भनडम्बरे च हृदये कीर्तिप्ररोहे च मे कामाक्ष्या मृदुलस्मितां सुनिकरा दक्षान्तके वीक्षणे मन्दाक्षग्रहिला हिमद्युतिमयूख आक्षेपदीपाङ्कुराः दाक्ष्यं पक्ष्मलयं तुमाक्षिकगुड द्राक्षाभवं वाक्षु मे सूक्ष्मं मोक्षपथं निरीक्षितुमपि प्रक्षालयेयुर्मनः जात्या शीतलशीतलानि मधुराण्येतानि पूतानि ते गाङ्गानीव पयांसि देवि पटला न्यल्पस्मितज्योतिषां येनः पङ्कपरम्परा मलिनता एकाम्रनाथप्रिये प्रज्ञानात्सुतरां मदीयदिषणां प्रक्षालयन्तु क्षणात् अस्त्रान्तं परतन्त्रितः पशुपति स्त्वन्मन्दहासाङ्कुरै श्रीकामाक्षि तदीयवर्णसमता सङ्गेन संकामहे इन्दुं नाकधुनीं च शेखरयते मालां च दत्तेन वै वैकुण्ठैरवकुण्ठनं च कुरुते धूलीचयैर्भास्मनैः श्रीकाञ्चीपुरदेवते मृदुवच सौरभ्यमुद्रास्पदम् प्रौढप्रेमलता नवीनकुसुमं मन्दस्मितं तावकम् मन्दं कन्दळति प्रियस्य वदना लोके समाभाषणे श्लक्ष्णे कुट्मलति प्ररूढपुलके चाश्लेषणे पुल्लति किं त्रैस्रोतसमम्बिके परिणतं स्रोतश्चतुर्थं नवम् पीयूषस्य समस्ततापहरणं किं वा द्वितीयं वपुः किं स्वित्वन्निकटं गतं मधुरिमाभ्यासाय नव्यम्पय श्रीकाञ्चीपुरनायकप्रियतमे मन्दस्मितं तावकम् भूषा वक्त्रसरोरुहस्य सहजा वाचां सखी शाश्वती नीवी विभ्रमसन्ततेः पशुपतेः सौधीदृशां पारणा जीवातुर्मदनश्रियस्य सिरुचे रुच्चाटनी देवता श्रीकामाक्षि गिरामभूमिमयते हासप्रभामञ्जरी सूतिस्वेतिमकन्दळस्य वसतिः शृङ्गारसारश्रियः पूर्तिः सूक्तिझरीरसस्य लहरी कारुण्यपाथोनिधेः वाटी काचन कौसुमी मधुरिम स्वाराज्यलक्ष्म्यास्तव श्रीकामाक्षि ममास्तु मङ्गलकरी हासप्रभा चातुरी जन्तूनां जनिदुःखमृत्युलहरी सन्तापनं कृन्ततः प्रौढानुग्रहपूर्णशीतलरुचो
नित्योदयं बिभ्रतः श्रीकामाक्षि विसृत्वरा इव करा हासाङ्कुरास्ते हठाद् आलोकेन निहन्युरन्धतमस स्तोमस्य मे सन्ततिम् उत्तुङ्गस्तनमण्डलस्य विलस लावण्यलीलानटीरङ्गस्य स्फुटमूर्ध्वसीमनिमुहुः प्राकाश्यमभ्येयुषी श्रीकामाक्षि तव स्मितद्युतिततिर्बिम्बोष्टकान्त्यङ्कुरैः चित्राविद्रुममुद्रितां वितनुते मौक्तीं वितानश्रियम् स्वाभाव्यात्तव वक्त्रमेव ललितम् सन्तोषसम्पादनम् शम्भोः किं पुनरञ्चितस्मितरुचः पाण्डित्यपातीकृतम् अम्भोजं स्वत एव सर्वजगतां चक्षुः प्रियं भावुकम् कामाक्षि स्फुरिते शरद्विकसिते कीदृग्विधं भ्राजते पुंभिर्निर्मलमानसैर्विदधते मैत्रीरसं निर्मलां कर्तुं कर्मलयं च निर्मलतमां कीर्तिं लभन्तेतरां सूक्तिं पक्ष्मलयन्ति निर्मलगुणां यत्तावकाः सेवकाः तत्कामाक्षि तव स्मितस्य कलया नैर्मल्यसीमानिधेः आकर्षन्नयनानि नाकि सदसां शैत्येन संस्तम्भयन् इन्दुं किं च विमोहयन् पशुपतिं विस्वार्तिमुच्चाटयन् हिंसन् संसृतिडम्बरं तव शिवे हासाह्वायो मान्त्रिक श्रीकामाक्षि मदीयतापतमसो विद्वेषणे चेष्टताम् क्षेपीयः क्षपयन्तु कल्मषभयान् यस्माकम् अल्पस्मितज्योतिर्मण्डलचङ्क्रमाः तव शिवे कामाक्षि रोचिष्णवः पीडाकर्मठकर्मघर्मसमय व्यापारतापानलश्रीपातानवहर्ष वर्षणसुधा स्रोतस्विनी सीकराः श्रीकामाक्षि तव स्मितैन्दवमहः पूरे परिस्फूर्जति प्रौढां वारिधि चातुरीं कलयते भक्तात्मनां प्रातिभं दौर्गत्यप्रसरास्तमः पटलिका साधर्म्यमाभिभ्रते सर्वं कैरवसाहचर्यपदवी प्रीतिं न धत्ते पदम् मन्दारादिषु मन्मधारि महिषि प्राकास्य रीतिं निजां कादाचित् कतया विसङ्ख्य बहुशो वैसद्यमुद्रागुणः श्रीकामाक्षि तदीयसङ्गमकला मन्दीभवत्कौतुकः सातत्येन तव स्मिते वितनुते स्वैरासनावासनाम् इन्धाने भववीतिहोत्र निवहे कर्मौघचण्डानिलप्रौढिम्ना बहुलीकृते निपतितं सन्तापचिन्ताकुलं मातर्मां परिषिञ्च किञ्चिदमलैः पीयूषवर्षैरिव श्रीकामाक्षि तव स्मितद्युतिकणैः शैशिर्यलीलाकरैः भाषाया रसनाग्रकेलनजुषः शृङ्गारमुद्रा सखी लीलाजातरतेः सुखेन नियम स्नानाय मेनात्मजे श्रीकामाक्षि सुधामयी वसिशिरा स्रोतस्विनीतावकी गाढानन्दतरङ्गिता विजयते हासप्रभा चातुरी संतापं विरलीकरोतु सकलं कामाक्षि मच्चेतना मज्जन्ती मधुरस्मिता मरधुनी कल्लोलजालेषु ते
नैरं पर्यमुपेत्य मन्मथमरुल् लोलेषु येषु स्फुटम् प्रेमेन्दुः प्रतिबिम्बितो वितनुते कौतूहलं धूर्जटे चेतः क्षीरपयोधिमन्दनचलद् रागाख्यमन्दाचल क्षोभव्यापृतिसम्भवां जननि ते मन्दस्मितश्रीसुधा स्वादं स्वादमुदीतकौतुकरसा नेत्रत्रयी स्याङ्करी श्रीकामाक्षि निरन्तरं परिणमत्यानन्दवीचीमयी आलोके तव पञ्चसायकरिपोम् उद्दामकौतूहलप्रेम्खत् मारुतघट्टनप्रचलितात् आनन्ददुग्धाम्बुदेः काचिद्वीचिरुदञ्चति प्रतिनवा संवित्प्ररोहात्मिका तां कामाक्षि कवीश्वरा स्मितमिति व्याकुर्वते सर्वदा सूक्तिः सीलयते किमद्रितनये मन्दस्मितात्ते मुहुः माधुर्यागमसम्प्रदायमथवा सूक्तेर्नु मन्दस्मितम् इत्थं कामपि गाहते मम मनः सन्देहमार्गभ्रमीं श्रीकामाक्षि न पारमार्थ्यसरणि स्फूर्तौ निधत्ते पदम् क्रीडालोलकृपासरोरुहमुखी सौदाङ्गणेभ्यः कविश्रेणीवाक्परिपाटिकामृतझरी सूतीगृहेभ्यः शिवे निर्वाणाङ्कुरसार्वभौमपदवी सिंहासनेभ्यस्तव श्रीकामाक्षि मनोज्ञमन्दहसित ज्योतिष्कणेभ्यो नमः आर्यामेव विभावयन्मनसि यः पादारविन्दं पुरः पश्यन्नारभते स्तुतिं स नियतं लब्ध्वा कटाक्षौच्छविम् कामाक्ष्या मृदुलस्मितां सुलहरी ज्योत्स्ना वयस्यान्विताम् आरोहत्यपवर्गसौधवलभीम् आनन्दवीचीमयी।